नमस्ते मित्राणि, अद्य अहं सायंकाले एवमेव पर्यटनार्थम् आगतवान् आसम्। तदा मया एकं दृश्यं दृष्टं। किं नाम तत्र पश्यन्तु, JCB स्वीकृत्य वृक्षाणां छेदनं कुर्वन्तः सन्ति। तद्दृष्ट्वा मम मित्रेण एकः श्लोकः स्मृतः। सुभाषितं वदतु भो। नाम शृण्वन्तु सर्वे, एषः श्लोकः सर्वैः अवधेयः। अस्य अर्थः अवधेयः। पुष्पं पुष्पं विचिन्विता मूलच्छेदन्न कारयेत्, मालाकार इवारामो न यथाङ्गारकारकः इति श्लोकं ज्ञात्वा, नाम अस्य श्लोकस्य अर्थं ज्ञात्वा टिप्पण्यां सर्वे लिखन्तु। अतः वदामि, कृपया वृक्षाणां छेदनं मा कुर्वन्तु। यदि वयम् इदानीमेव वृक्षाणां छेदनं कुर्मः तर्हि अग्रे अस्माकं नाम भविष्यकाले अस्माकं कृते श्वासाय वायुः अपि न भवति। अतः कृपया वृक्षस्य छेदनं मा कुर्मः, वृक्षस्य स्थापनं कुर्मः इति उक्त्वा विरमामि।